इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। पाकिस्तानेन गतरात्रौ लेहतः सरक्रीक पर्यन्तं 38 स्थानेषु प्रायः 400 ड्रोन यन्त्राणाम् उपयोगेन सूचना संग्रहणस्य दुष्प्रयासः कृतः। भारतीय सेनया एतेभ्यः बहूनि पातितानि। भारतीय सशस्त्र सैन्येन पाकिस्तानद्वारा भारतस्य उत्तर पश्चिम क्षेत्रयोः कृताः आक्रमणस्य दुष्प्रयासाः गतरात्रौ विफलीकृताः। रक्षामन्त्री राजनाथ सिंहः अद्य नवदिल्ल्याम् उच्चस्तरीय सभायां त्रिभिः सैन्यप्रमुखैः सह सुरक्षास्थितेः समीक्षां कृतवान्। सीमा सुरक्षा बल सैन्येन सम्बा क्षेत्रे अन्ताराष्ट्रिय सीम्नि सीमोल्लंघन दुष्प्रयासरताः 7 आतंकवादिनः निहताः। सर्वकारेण सर्वाभ्यः वार्तावाहिनीभ्यः प्राविधिक मञ्चेभ्यः जनेभ्यश्च रक्षाकार्याणां सुरक्षाबलानाम् आवागमनस्य च सजव प्रसारणम् अथवा वास्तविक समये प्रतिवेदनात् दूरमेव स्थातुं परामर्शाः प्रदत्ताः। वर्तमान स्थितिः अभिलक्ष्य भारतीय रेलवे द्वारा जम्मूतः उधमपुरतः च दिल्लीं प्रति विशेष रेलयानानि सञ्चाल्यन्ते। अपि च पाकिस्तान सर्वकारेण एतस्य अन्ताराष्ट्रिय संयोगिनः ऋणार्थं सम्प्रार्थिताः। अथ वार्ताः विस्तरेण। पाकिस्तानेन गतरात्रौ लेहतः सरक्रीक पर्यन्तं 38 स्थानेषु प्रायः 400 ड्रोन यन्त्राणाम् उपयोगेन सूचना संग्रहणस्य दुष्प्रयासः कृतः। भारतीय सशस्त्र सेनया एतेषु बहूनि ड्रोन यन्त्राणि गतिज इति काइनेटिक, अगतिशील इति नॉन काइनेटिक उपायैः पातितानि। नवदिल्ल्यां वार्ताहर सम्मेलने भारतीय सेनायाः कर्नल सोफिया कुरैशी इत्यनया प्रोक्तं यत् पाकिस्तानी सेना सैन्य मूल संरचनायाः लक्ष्यीकरणस्य अभिप्रायेण सम्पूर्ण पश्चिम सीमायां भारतीय वायुक्षेत्रस्य अनेकवारम् उल्लङ्घनं कृतवती। सा अवदत् न केवलम् एतदेव, ते नियन्त्रणरेखायाः पार्श्वे बृहत् कैलिबर शस्त्राणि अपि प्रक्षिप्तवन्तः। सा अवदत् यत् एतादृशानां बृहत् प्रमाणेन विमानप्रवेशानाम् उद्देश्यं वायुरक्षा प्रणालीनां परीक्षणं, गुप्तचर संग्रहणं चास्तीति। अंतर्राष्ट्रीय सीमा और नियंत्रण रेखा पर लेह से लेकर सरक्रीक तक 36 स्थानों पर 300 से 400 लगभग ड्रोनों का इस्तेमाल घुसपैठ का प्रयास करने के लिए किया गया। भारतीय सशस्त्र बलों ने काइनेटिक व नॉन काइनेटिक साधनों का उपयोग करके इनमें से कई ड्रोन्स को मार गिराया। इतने बड़े पैमाने पर हवाई घुसपैठों का संभावित उद्देश्य वायु रक्षा प्रणालियों का परीक्षण करना और खुफिया जानकारी इकट्ठा करना था। भारतीय सशस्त्र सैन्येन पाकिस्तानद्वारा भारतस्य उत्तर पश्चिम क्षेत्रयोः कृताः आक्रमणस्य दुष्प्रयासाः गतरात्रौ विफलीकृताः। समग्र रक्षा विभाग मुख्यालयद्वारा प्रदत्त सूचनानुसारं पाकिस्तानेन भारतीय सैन्य स्थानकानि अभिलक्ष्य जम्मू, उधमपुर, पठानकोटानाम् उपरि तथा च अन्ताराष्ट्रिय सीम्नः निकटवर्तिनां क्षेत्राणाम् उपरि आक्रमणस्य दुष्प्रयासाः विहिताः। तत्रैव भारतीय सैन्येन सर्वे ईदृशाः आक्रमणप्रयासाः पूर्णतया विफलीकृताः। एतदन्तर्गतं कापि प्राणहानिः न सञ्जाता। पाकिस्तानेन 8 प्रक्षेपकास्त्राणि जम्मू काश्मीर क्षेत्रयोः सतवारी, सम्बा, आरएसपुरा, अर्निया इत्येतानि अभिलक्ष्य प्रक्षेपितानि आसन्। वायव्य रक्षाप्रणाल्या एतानि सर्वाणि वायौ एव नष्टीकृतानि। तत्रैव सीमा सुरक्षा बल सैन्येन सम्बा क्षेत्रे अन्ताराष्ट्रिय सीम्नि सीमोल्लंघन दुष्प्रयासरताः 7 आतंकवादिनः निहताः। अयम् उल्लंघन दुष्प्रयासः निदर्शन प्रणाल्या अवलोकितः तथा च सैन्येन पूर्णतया विफलीकृतः। अस्मिन् दुष्प्रयासे पाकिस्तान सैन्यम् आतंकवादिनां साहाय्यं गुलिकाचालनद्वारा कुर्वदासीत्। भारतीय सैन्येन पाकिस्तान सैन्यस्य धनधार स्थानकस्य महती हानि कृता। विदेश सचिवः विक्रम मिस्त्री ह्यः उक्तवान् यत् भारतं विषयं प्रसारयितुं नैच्छति। भारतेन केवलम् आतंकवादिनां स्थानानि एव नष्टीकृतानि। विंग कमाण्डर व्योमिका सिंह इत्यनया उक्तं यत् भारतं तदेव विषयं न प्रसारयिष्यति यदा पाकिस्तानमपि एतत् सम्मानयति।
Pakistan's irresponsible behavior again came to fore. Pakistan did not close its civil airspace despite it launching a failed unprovoked drone and missile attack on 7th May at 8:30 hours in the evening. Pakistan is using civil airliners as a shield, knowing fully well that its attack on India would elicit a swift air defense response. This is not safe for the unsuspecting civil airliners, including the international flights which were flying near IB between India and Pakistan. रक्षामन्त्रिणः राजनाथसिंहस्य अध्यक्षतायाम् अद्य नवदिल्ल्याम् उच्चस्तरीय सभायां पश्चिमीय सीमायाः सुरक्षास्थितेः समीक्षा कृता। भारतीय सशस्त्र सेनायाः परिचालन सज्जतायाश्च समीक्षा त्रिभिः सैन्यप्रमुखैः सह जाता। उपवेशने रक्षा प्रमुखः जनरल अनिल चौहानः, सेना प्रमुखः जनरल उपेन्द्र द्विवेदी, एयर चीफ मार्शल अमरप्रीत सिंहः, नौसैन्य प्रमुखः एडमिरल दिनेश के त्रिपाठीश्च उपस्थिताः आसन्। सभायां रक्षा सचिवः आर.के. सिंहः अपि उपस्थितः आसीत्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सर्वकारेण सर्वाभ्यः वार्तावाहिनीभ्यः प्राविधिक मञ्चेभ्यश्च जनेभ्यः रक्षाकार्याणां सुरक्षाबलानाम् आवागमनस्य च सजव प्रसारणात् अथवा वास्तविक समये प्रतिवेदनात् दूरमेव स्थातुं परामर्शाः प्रदत्ताः। सामाजिक पटलीयैकस्मिन् सन्देशे रक्षामन्त्रालयेन सूचना प्रसारण मन्त्रालयस्य पूर्ववृत्तपत्रस्य उद्धरणं प्रदत्ता उक्तं यत् एतादृशीनां संवेदनशीलानां स्रोताधारित सूचनानां प्रकटीकरणेन परिचालन प्रभावशीलतायां समावहनं भवितुं शक्नोति, जनजीवन हानिरपि भवितुं शक्नोति। मन्त्रालयेन कारगिल युद्धं 11 आक्रमणं, कन्धारापहरणं चेत्यादीनां पूर्वघटनानाम् उल्लेखं कुर्वता एतत् समापृष्टम्। वर्तमानस्थितिः अभिलक्ष्य भारतीय रेलवे द्वारा जम्मूतः उधमपुरतश्च दिल्लीं प्रति विशेष रेलयानानि सञ्चाल्यन्ते। रेलयान संख्या 046112 यस्मिन् 12 अनारक्षिताः तथा च 12 आरक्षिताश्च कोशाः वर्तन्ते। अद्य प्रातः पादोनदशवादने जम्मूतः प्राचलत्, तत्रैव पादोनैकवादने उधमपुरतः वन्दे भारत यानस्य अपि व्यवस्था आसीत्। अद्य सायं 7 एकम् आरक्षितयानं जम्मूतः प्रचलिष्यति। पाकिस्तान सर्वकारेण एतस्य अन्ताराष्ट्रिय सहयोगिनः सम्प्रार्थिताः यत् ते इतोपि अधिकं ऋणं पाकिस्तानाय यच्छन्तु, यतोहि पाकिस्ताने महती हानिः सञ्जाता अस्ति। पाकिस्तान सर्वकारस्य वाणिज्य विभागः सामाजिक सञ्चारपटले एकस्य सन्देशस्य माध्यमेन एतद् लिखितवान् यत् वयम् अन्ताराष्ट्रिय सहयोगिनः सम्प्रार्थयामः यदस्माकं वित्तीयापणम् अपि निरन्तरं क्षीणताम् उपयाति, तथा च अत्र आक्रमणकारणेनपि हानिर्जायते, अतः भवन्तः अस्माकं सहायतां कुर्वन्तु इति। देशे आवश्यक प्रणालीनां सेवानां च सुचारु सञ्चालनं सुनिश्चेतुं प्रशासनं सर्वविध प्रयत्नान् करोति। राष्ट्रिय सुरक्षया सम्बद्धाः सद्य एव घटितानां घटनाक्रमाणाम् आलोके राष्ट्रिय सज्जतायै अन्तर्मन्त्रालयीय समन्वयाय च विभिन्नैः मन्त्रालयैः विभागैश्च पदक्षेपाः उत्थापयन्ते। दिल्ली विमानस्थानकात् प्रचल्यमानाः 38 विमानसेवाः निरस्तीकृताः। एतासु 4 अन्ताराष्ट्रिय प्रापणसेवाः, 5 अन्ताराष्ट्रिय प्रस्थानसेवाः, 63 प्राप्तेः गृहसेवाः, 66 प्रस्थानगृहसेवाश्च सन्ति। भारतस्य दृष्टिकोणेन आतंकवादस्य निवारणाय अन्ताराष्ट्रिय समुदायानां सशक्तं समर्थनं प्राप्तम् अस्ति, यतः सः ऑपरेशन सिन्दूर इत्यस्य आरम्भं कृतवान् इति। अमेरिका, यूके, इस्राएल, सऊदी अरब, कतर, यूएई इत्यादयः देशाः भारतस्य स्थितिं समर्थितवन्तः। यूरोपीय संघस्य 27 सदस्यदेशाश्च एकीकृतं दृढं च वक्तव्यं प्रकाशितवन्तः। अमेरिकीय राष्ट्रपतिः डोनाल्ड ट्रम्पः भारतेन सह एकतां प्रकटितवान्।
आतंकवादस्य निवारणे तस्य सार्वभौमाधिकारस्य पुष्टिं कृतवान् इति वार्ताः।